वीडियो ओपन कृत्वा पाठयतु। मम सः अभ्यासः नास्ति, किञ्चित् प्राक्टीस् कृत्वा करोमि। भवती प्राक्टीस् करोतु, कृष्णमहोदय स्वीकरोतु, तदनन्तरं स्वीकरोतु। किमित्युक्ते इदानीम् आगत्य उपविष्टवती, पाठयामि वा मास्तु वा? सः करोति, छात्राणाम् एतत् न भवति, वीडियो ओपन् न करोति चेत् पाठनम् अन्तः न गच्छति छात्राणाम्। अस्तु, चिन्ता विषयः अद्य पाठयामि, श्वः पश्यामि। अस्तु, येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रीगुरुभ्यो नमः। तत्र रामः रामौ रामाः इति रूपं, पुनश्च हे राम हे रामौ हे रामाः। तत्र हे राम इत्यत्र एकवचनं सम्बुद्धिः इति सुप्रत्ययस्य सम्बुद्धिसंज्ञा, ततश्च एङ् ह्रस्वा सम्बुद्धेः इति सूत्रेण तत्र सुप्रत्ययस्य लोपः क्रियते। ततश्च हे राम इति रूपं भवति। तत्र यद्यपि इदं सूत्रम् अङ्गाधिकारे नास्ति, अथापि अङ्गस्य आक्षेपः क्रियते। अङ्गस्य इति यत् विशेष्यवाचकं पदं तस्य एङ् ह्रस्वाभ्यां विशेषणं क्रियते। ततश्च एङन्तस्य ह्रस्वान्तस्य अङ्गस्य अङ्गात् परस्य हलः लोपः स्यात् इति सूत्रस्य अर्थः सिद्ध्यति। हे कतरत् कुलेति रूपं सिद्ध्यति। तत्र अङ्गस्य इति कुतः अनुवृत्तिः अपेक्षिता, अङ्गस्य इत्यस्य आक्षेपः कुतः कर्तव्यः इति चेत् तत्र हे कतरत् कुलेति उदाहरणं दीयते। तत्र तावत् हे कतरत् इत्यत्र ह्रस्वान्तम् अङ्गं नास्ति इत्यतः तस्मात् परस्य तकारस्य लोपः न भवति। हे कतरत् इत्येव तत्र रूपं सिद्ध्यति। ततश्च तत्र एङ् ग्रहणं किमर्थम् इति उक्तं, हे विष्णु इति तत्र उदाहरणं दत्तं। पुनः अत्र हि परत्वा नित्यत्वाच्च सम्बुद्धिगुणे कृते ह्रस्वात् परत्वं नास्ति इति तत्र तन्नाम आदौ ह्रस्वस्य गुणः इत्यनेन गुण एव भवति। ततश्च गुणे सति तत्र ओकारः पुनः एकारश्च मिलति। एकारः पुनः ओकारश्च न ह्रस्ववर्णः इत्यतः तस्मात् परस्य हलः लोपः न प्राप्नोति। अतः अवश्यम् अस्मिन् सूत्रे एङ् ग्रहणं करणीयमेव। तदानीम् एङन्तात् ह्रस्वान्तात् अङ्गात् हल्लुप्यते इति उक्तत्वात् प्रकृते विष्णो पुनः हरे इति उभयत्रापि एङन्तत्वात् तस्मात् परस्य हलः लोपः भवति। ततश्च हे हरे हे विष्णो इति रूपं च सिद्ध्यति। ततश्च इत्थञ्च तत्र रूपाणि एवं सन्ति, रामः रामौ रामाः, हे राम हे रामौ हे रामाः। पुनश्च रामं रामौ रामान् इति रूपं तत्र भवति। द्वितीया एकवचने रामम् इति रूपं, पुनः द्वितीया द्विवचने रामौ इति रूपं, पुनः द्वितीया बहुवचने रामान् इति च तत्र रूपं। कथं सिद्ध्यति इति चेत् तत्र आदौ कथ्यते राम इति शब्दः तस्मात् द्वेकयोर्द्विवचनैकवचने इति सूत्रेण एकत्वविवक्षायाम् अम् प्रत्ययः क्रियते। राम अम् इति जातम्। अस्यां दशायां पूर्वत्र अस्माभिः किञ्चित् सूत्रमुक्तमासीत् यत् प्रथमयोः पूर्वसवर्णः इति सूत्रम्। अकः प्रथमा द्वितीययोः अचिपरे पूर्वसवर्णदीर्घः एकादेशः स्यात्। अत्र राम अम् इति अस्ति। राम इत्यत्र मकारोत्तरवर्ती अकारः अस्ति, अम् इत्यत्र अकारः अस्ति। ततश्च एषः अम् प्रत्ययः द्विवचनसम्बद्धः इति कृत्वा तस्मिन् परे द्वयोः अच्वर्णयोः तत्र पूर्वसवर्णदीर्घः प्राप्ते सति तत्र अपरं सूत्रं कथ्यते अमिपूर्वः इति सूत्रम्। इदं च सूत्रं पूर्वरूपविधायकं सूत्रम्। तत्र अर्थस्तावत् लिख्यते अकः अम्यचि परतः पूर्वरूपम् एकादेशः स्यात् इति। अकः अकः नाम अक्वर्णानाम्, अमि अचि परतः अम् नाम एष एव प्रत्ययः। एषः अन्यत्रापि भवति पचध्वम् इत्यादौ, सोऽपि अम् प्रत्ययः। अम् प्रत्ययः अकः अमि अचि अम् प्रत्ययसम्बन्धी यः अच्वर्णः तस्मिन् वर्णे परे परतः पूर्वरूपम् एकादेशः स्यात् इति सूत्रस्य अर्थः। अकः पूर्वत्र अक्वर्णाः स्युः, पुनः उत्तरत्र अम् प्रत्ययः भवेत्, अम् प्रत्ययसम्बन्धी
अच्वर्णः भवेत् तदानीं तयोः द्वयोः स्थाने पूर्वरूपम् एकादेशः स्यात्। प्रकृते राम इति शब्दः अस्ति, तस्माद् उत्तरत्र अम् प्रत्ययः अस्ति, राम अम् इति जातं। राम इत्यत्र मकारोत्तरवर्ती अकारः अक्वर्णः, पुनः अम् इत्यत्र अम् प्रत्ययसम्बन्धी अच्वर्णः अकारः अस्ति। तयोः द्वयोः स्थाने पूर्वत्र रूपं पूर्वरूपं तन्नाम राम इत्यत्र यः मकारोत्तरवर्ती अकारः अस्ति सः एकादेशः भवति। अकसवर्णे दीर्घः इति आदौ प्राप्नोति, तद् बाधित्वा प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः प्राप्नोति। तमपि पूर्वसवर्णदीर्घं प्रपाद्य अमिपूर्वः इति सूत्रेण तत्र पूर्वरूपं विधीयते। इत्थञ्च राम अम् अस्यां दशायाम् अकार अकारयोः स्थाने पूर्वरूपं तन्नाम अकारः एकादेशः भवति। ततश्च राम आ पुनः तयोः द्वयोः स्थाने अकारः रामम् इति रूपं सिद्ध्यति। सुप्तिगन्तं पदम् इत्यनेन तस्य पदसंज्ञा भवति। अकः अमि अतिपरतः पूर्वरूपम् एकादेशः स्यात्। रामम् इति रूपं। पुनश्च रामौ तन्नाम द्वितीया विभक्ति द्विवचन प्रत्ययः। राम पुनः सु औजस् अम् औट् प्रत्ययः। तत्र टकारस्य इत्संज्ञा भवति, राम औ इति जायते। पूर्ववदेव आदौ वृद्धिरेचि इत्यनेन वृद्धिः प्राप्नोति, बाधित्वा प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घः प्राप्नोति। तदपि प्रबाध्य तस्य नादिचि इत्यनेन प्रतिषेधः उच्यते, पुनः वृद्धिरेचि इत्यनेन वृद्धिर्भवति। ततश्च रामौ इति रूपं सिद्ध्यति। इत्थञ्च रामः रामौ रामाः, हे राम हे रामौ हे रामाः, रामं रामौ। इतः परं रामान् इति रूपं तत्र वक्तव्यम्। रामशब्दः, रामशब्दस्य शस् प्रत्ययः बहुषु बहुवचनम् इति सूत्रेण तत्र शस् प्रत्ययः विधीयते। राम इत्यस्मात् शस् प्रत्ययः। तत्र शस् इत्यत्र शकारस्य सर्वादौ इत्संज्ञा तत्र वक्तव्या। तद्विधायकं सूत्रं कथ्यते लशक्व तद्धिते इति सूत्रम्। तद्धितवर्ज्यप्रत्ययाद्याः लशकवर्गाः इतः स्युः। तन्नाम प्रकृतसूत्रेण लकारस्य शकारस्य पुनः कवर्गस्य कवर्गाः सर्वेपि वर्णाः पञ्चापि वर्णाः अत्र स्वीक्रियन्ते। लकारस्य शकारस्य कवर्गीयाणां च अनेन सूत्रेण इत्संज्ञा विधीयते। तद्धितवर्ज्याः परन्तु लकारः शकारः पुनः कवर्गीयाः वर्णाः प्रत्ययस्य आदौ विद्यमानाः भवेयुः। प्रत्ययस्य आदौ विद्यमानानाम् एतेषां वर्णानाम् अनेन सूत्रेण इत्संज्ञा भवति। परन्तु लशकु अतद्धिते इति उच्यते। अतद्धिते नाम तत्र निषेधांशः। सर्वत्र प्रत्ययस्य आदौ विद्यमानानां लशकवर्गाणाम् इत्संज्ञा भवति इति नाभिप्रायः। किन्तु यदि सः प्रत्ययः तद्धितप्रत्ययः भवति चेत् तदानीम् अनेन सूत्रेण इत्संज्ञा न भवति। तद्धितप्रत्ययस्य आदौ यदि लकारः अस्ति चेत्, तद्धितप्रत्ययस्य आदौ यदि शकारः अस्ति चेत्, तद्धितप्रत्ययस्य आदौ यदि कवर्गीयाः वर्णाः यदि भवन्ति चेत् तर्हि तत्र इत्संज्ञा नास्ति। तत्र एकैकशः इति उच्यते। एकैकशः तत्र शस् इति कश्चन प्रत्ययः। शस् इति प्रत्ययः। शस् इति प्रत्ययः तद्धितसंज्ञकः प्रत्ययः। तद्धितसंज्ञकः प्रत्ययः इत्यतः तत्र शकारस्य इत्संज्ञा नास्ति। अतः एकैकशः शकारः श्रूयते तत्र। एवमेव कन् इति कश्चन प्रत्ययः अस्ति। कन् इति प्रत्ययः, कन् प्रत्ययः। तत्रापि नकारस्य इत्संज्ञा क्रियते, परन्तु ककारस्य इत्संज्ञा तावत् न क्रियते। यतोहि सः कन् इति तद्धितप्रत्ययः इति हेतोः। इत्थञ्च तद्धितप्रत्ययं वर्जयित्वा अन्यत्र स्थले यदि एते वर्णाः भवन्ति चेत् तेषाम् इत्संज्ञा अवश्यं भविष्यति। इत्थञ्च तद्धितवर्ज्यप्रत्ययाद्याः लशकवर्गाः इतः स्युः इति प्रकृतसूत्रस्य अर्थः। इति शसः शस्य इत्संज्ञा शस् प्रत्ययस्य शकारस्य। परन्तु एषः यः शस् प्रत्ययः अस्ति सः न तद्धितप्रत्ययः किन्तु सुप्रत्ययः इत्यतः तस्य इत्संज्ञा भवत्येव। तत्र अस् इति तिष्ठति। परन्तु सकारस्यापि हलन्त्यम् इति सूत्रेण इत्संज्ञा प्राप्नोति। न विभक्तौ तुस्माः इति सूत्रेण तस्य प्रतिषेधः भवति। इत्थञ्च राम अस् इति जातम्।
ततश्च तत्र सर्वादौ अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। बाधित्वा अतो गुणे इत्यनेन पररूपं प्राप्नोति। तदपि बाधित्वा प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः तत्र भवति। राम अस् ततश्च पूर्वस्य दीर्घः पूर्वसवर्णस्य दीर्घः रामास् इति रूपं भवति। रामास्। अस्यां दशायां किञ्चित् सूत्रं कथ्यते। तस्मात् छसो नः पुंसि इति सूत्रम्। तस्मात् छसः नः पुंसि कृतपूर्वसवर्णदीर्घात् परः यः शसः सकारः तस्य नः स्यात् पुंसि इति अस्य सूत्रस्य अर्थः। कृतसवर्णदीर्घात् परः अस्य सूत्रस्य प्रवृत्तेः प्राक् तत्र पूर्वसवर्णदीर्घः कृतः स्यात्। अतः एव तस्मात् इति उच्यते। तस्मात् नाम कस्मात् तद्दिति शब्दः, तद्दिति सर्वनामशब्दः, सर्वनाम्नां पूर्वपरामर्शित्वम् इति उच्यते। तस्मात् नाम कस्मात् इति चेत् पूर्वसवर्णदीर्घात् इत्यर्थः तत्र स्वीकरणीयः। अतः सर्वादौ पूर्वसवर्णदीर्घः तत्र विहितः स्यात्। तदुत्तरमेव अस्य सूत्रस्य सञ्चारः भवति। तस्मात् कृतपूर्वसवर्णदीर्घात् परः यः शसः सकारः। इदानीम् अत्र पश्यन्तु। राम अस्ति अस्ति। राम अस्ति दशायां मकारोत्तरवर्ती आकारस्य तत्र दीर्घः क्रियते। द्वयोः अकारयोः स्थाने दीर्घः क्रियते। रामास् इति रूपं जायते। रामास् इत्यत्र यः आकारः अस्ति सः आकारः कथं निष्पन्नः? पूर्वसवर्णदीर्घेन निष्पन्नः। तस्मात् परः यः सकारः सः सकारः शस् प्रत्यय संबंधी सकारः भवेत्। अतः प्रकृतसूत्रस्य केवलं द्वितीया बहुवचने एव प्रवृत्ति, अन्यत्र प्रकृतसूत्रस्य प्रवृत्तिर्नास्ति। इत्थञ्च कृतसवर्णदीर्घात् परः यः शसः सकारः अत्र सर्वम् अस्ति। रामास् इत्यत्र कृतसवर्णदीर्घः आकारः अस्ति, तस्मात् परत्र सकारः अस्ति। स च सकारः शस्प्रत्ययसम्बद्ध एव। तादृशसकारस्य अनेन सूत्रेण नकारादेशः भवति। इत्थञ्च रामान् इति रूपं सिद्ध्यते। परन्तु इदम् एषः नकारादेशः सर्वत्र न भवति। इदानीं शस्प्रत्ययः पुल्लिङ्गबोधकशब्दानामपि क्रियते, स्त्रीलिङ्गवाचकशब्दानामपि क्रियते, नपुंसकलिङ्गवाचकशब्दानामपि सर्वत्रापि क्रियते। शस्प्रत्ययः त्रिषु स्थलेषु अपि मिलति। परन्तु एषः नकारादेशः केवलं पुल्लिङ्गे एव भवति, स्त्रीलिङ्गे पुनः नपुंसकलिङ्गे च न भवति। अतः वनं वने वनानि, वनं वने वनानि इति नास्ति, वनानि इत्येव तत्र क्रियते। रमा रमे रमाः, रमा रमे रमां रमे रमाः, तत्र रमान् इति नास्ति। इत्थञ्च केवलं पुल्लिङ्गे एव अस्य प्रवृत्तिः। परन्तु अस्य सूत्रस्य प्रवृत्तेः प्राक् तत्र पूर्वसवर्णदीर्घः विहितः भवेत्। कृतपूर्वसवर्णदीर्घात् परः यः शसः सकारः तस्य नः स्यात् पुंसि। तादृश सकारस्य नकारादेशः भवति पुल्लिङ्गे। इत्थञ्च तत्र रामास् इति आसीत्, तस्मात् छसो नः पुंसि इति सूत्रेण नकारादेशे कृते रामान् इति रूपं सिद्ध्यति। रामान्। अस्यां दशायां तत्र कश्चन रामान् इत्येव रूपं तत्र विप्रतिपत्तिर्नास्ति, परन्तु अत्र नत्वस्य शङ्का क्रियते। रामान् इत्यत्र नकारः अस्ति, तस्य नत्वं भवति वा न वा इति तत्र आशंका कृता वर्तते। सर्वादौ तत्र नत्वविधायकं सूत्रम् अस्माभिः दृष्टम्। प्रथमं सूत्रं भवति रसाभ्यां नोडः समानपदे। नत्वस्य प्रमुखं निमित्तं भवति रेफः अथवा शकारः। रेफशकाराभ्यां परस्य नत्वं नाम सर्वदा नकारस्यैव विधीयते, नकारस्यैव नत्वं विधीयते। इत्थञ्च कनेक्षन् गतं वा? श्रूयते वा? महोदय श्रूयते। अत्र लूसिङ्ग् कनेक्षन् नास्ति। अस्तु अस्तु तत्र इदानीं नत्वस्य स्थानी भवति तत्र नकारः।
सर्वत्र यत्र इदानीं नत्वविधायकानि बहूनि सूत्राणि सन्ति सर्वत्रापि नत्वं कस्य भवति इति चेत् नकारस्यैव भवति अतः नकार एव स्थानी सर्वत्रापि रेफः पुनः शकारः भवेदेव रेफशकाराभ्यां परः यः नकारः तस्य नत्वं भवति इति एषः सामान्यतः सर्वत्र अर्थः स्वीकरणीयः रेफः एवं शकारः इदं रसाभ्यां नोणः समानपदे इति सूत्रेण रेफशकाराभ्यां साक्षात् परत्र यः नकारः अस्ति तस्य नकारादेशः विधीयते परन्तु तत्र किञ्चित् सूत्रं कथ्यते अट् कुप्पाङ् नुम्य वायेपि इति सूत्रम् अट् कवर्ग पवर्ग आङ् नुम् एतैः व्यस्तैः यथा सम्भवं मिलितैश्च व्यवधानेऽपि रसाभ्यां परस्य नस्य नः स्यात् समानपदे तत्र रसाभ्यां नोणः समानपदे इत्यनेन रेफशकाराभ्यां साक्षात् परः यः नकारः तस्य नत्वम् अनेन सूत्रेण विधीयते परन्तु इदं सूत्रं किं बोधयति इति चेत् अट् कवर्ग पवर्ग आङ् नुम् अट् नाम अट् प्रत्याहारे विद्यमानाः वर्णाः पुनः कवर्गः नाम कवर्गे विद्यमानाः वर्णाः पवर्गः नाम पवर्गे विद्यमानाः पञ्चवर्णाः आङ् नाम नु आङ् पुनः नुम् आङ् इति उपसर्गः तत्र ङकारस्य संज्ञा भवति आकारः नुम् नाम तत्र अनुस्वारस्य उपलक्षणम् इति अग्रे वक्ष्यते तत्र नुम् नाम सः अनुस्वारः इदानीं रसाभ्यां परः यः नकारः अस्ति चेत् तस्य नत्वं रसाभ्यां नोणः समानपदे इति सूत्रेण प्रायेण सर्वत्र विधीयते परन्तु इदं सूत्रं तत्र इतोपि किञ्चित् निमित्तं तत्र बोधयेत् सर्वत्र रसाभ्यां परः यः नकारः तस्यैव नत्वं भवति इति आशयः न रसाभ्यां रेफः शकारः अनन्तरं नकारः मध्ये यदि एते वर्णाः भवन्ति चेदपि अट् प्रत्याहारस्थाः वर्णाः कवर्गीयाः वर्णाः पवर्गीयाः वर्णाः आङ् पुनः नुम् एते वर्णाः भवन्ति चेदपि मध्ये व्यवधायकत्वेन तदानीमपि रेफशकाराभ्याम् उत्तरस्य नकारस्य नकारादेशः भवति अन्यथा यदि इदं सूत्रं नारभ्येत तर्हि सर्वत्र यत्र यत्र रेफः भवति तस्मात् परत्र नकारः भवति तस्यैव नत्वं स्यात् यत्र यत्र शकारः तस्मात् परत्र नकारः अस्ति तत्रैव नत्वं स्यात् परन्तु इदं सूत्रं किं बोधयति मध्ये व्यवधानम् अस्ति चेदपि नत्वं भवति तर्हि सर्वैः वर्णैः व्यवधाने सति भवति वा इति चेत् नास्ति एतैः वर्णैः अट् वर्णाः कवर्गीयाः वर्णाः पवर्गीयाः वर्णाः आङ् पुनः नुम् एतैः वर्णैः व्यवधानम् अस्ति चेदपि रसाभ्यां परस्य नकारस्य नत्वं भवति इति इदं सूत्रं बोधयति अट् कवर्ग पवर्ग आङ् नुम् एतैः व्यस्तैः यथा सम्भवं मिलितैश्च इदानीं पञ्चविधाः वर्णाः अत्र कथिताः किम् एतैः पञ्चवर्णैः अपि तत्र व्यवधानं भवेद् वा अथवा एकेन वर्णेन व्यवधानं भवेत् वा यद्वा अट् वर्णेन यद्वा कवर्गीयवर्णेन यद्वा पवर्गीयवर्णेन व्यवधानमस्ति चेत् नकारस्य नत्वं भवति वा इति चेत् तत्र निर्बन्धः नास्ति एकेन व्यवधाने सत्यपि तत्र किं भवति नत्वं भवति द्वाभ्यां व्यवधानेपि नत्वं भवति पुनः बहुभिः वर्णैः व्यवधाने सत्यपि तत्र णत्वं भवत्येव परन्तु ते च वर्णाः एतेषु मध्ये कश्चिदेकः भवेत् पञ्च वा भवेत् षड् वा भवेत् कति वा भवेत् परन्तु तादृशाः शब्दाः न सन्ति परन्तु तत्र निर्बन्धः नास्ति स एव वर्णः एक एव वर्णः पुनः द्वावेव वर्णौ इति निर्बन्धः नास्ति अत एव सः कथयति एतैः व्यस्तैः व्यस्ताः नाम पृथक् पृथक् यद्वा अट्वर्णः यद्वा कवर्गः यद्वा पवर्गीयः वर्णः व्यस्तैः यथा सम्भवं मिलितैश्च अथवा द्वौ वर्णौ त्रयः वर्णाः पञ्चवर्णाः इति एतैः तत्र एते वर्णाः भवन्ति चेदपि तत्र रसाभ्यां परस्य नकारस्य नत्वं भवति
एतैः व्यस्तैः यथासम्भवं मिलितैश्च व्यवधानेऽपि अतः अपि शब्दः प्रयुक्तः अपि शब्दस्य किं स्वारस्यम् इति चेत् तत्र यदि एवं न कथ्यते तर्हि सर्वत्र रसाभ्यां परस्यैव नकारस्य णत्वं स्यात् यतोहि तत् आद्यं सूत्रं भवति रसाभ्यां नोणः समानपदे रेफशकाराभ्यां परस्य नस्य नकारादेशः इति सर्वत्र रेफशकाराभ्यां परत्र यः नकारः अस्ति तस्यैव नकारादेशः स्यात् अतः सः एवं कथयति एतैः व्यवधाने सत्यपि नकारादेशः भवति परन्तु समानपदे समानं पदं कः अर्थः समानं पदम् असमानं पदम् इति अस्ति वा भेदः व्याकरणे समानं पदं पदं द्विविधं समानम् असमानं च कुत्रचिदस्ति वा श्रुतं वा अत्र समानशब्दस्य एकम् इत्यर्थः एकपदे एकं पदम् इत्यभिप्रायः न तु समानम् असमानम् इति अर्थः अत्र समानपदे इत्यस्य एकपदत्वे सति इत्यर्थः तन्नाम कः अभिप्रायः इति चेत् इदानीं नकारस्य नकारादेशः क्रियते तस्य निमित्तं रेफः शकारश्च निमित्तं पुनः स्थानी द्वयोः अपि एकस्मिन् शब्दे एव पदे एव विद्यमानं स्यात् इदानीं पदद्वयं भवति एकस्मिन् पदे रेफः भवति अपरस्मिन् पदे नकारः नत्वं नकारस्य क्रियते खलु अतः अपरस्मिन् पदे नकारः एवमस्ति चेत् तर्हि नत्वं कर्तुं शक्यते वा इति चेत् नास्ति रेफशकारौ यस्मिन् पदे भवतः तस्मिन्नेव पदे नकारः अपि भवेत् अतः समानपदे इति उच्यते एकपदे समानपदत्वं कुत्र अभिमतम् इति चेत् निमित्तं पुनः स्थानी इत्यनयोः अभिमतम् तयोः द्वयोः अपि एकस्मिन्नेव पदे विद्यमानं भवेत् एकत्र एकस्मिन् पदे निमित्तं भवति अपरस्मिन् पदे स्थानी भवति तदानीं नत्वं शक्यते णत्वं शक्यते वा इति चेत् नास्ति अतः समानपदे इति उच्यते इत्थञ्च अट् कवर्ग पवर्ग आङ् नुम् एतैः व्यस्तैः यथासम्भवं मिलितैश्च व्यवधाने अपि रसाभ्यां परस्य नस्य नः स्यात् समानपदे तत्र ये यानि पञ्च निमित्तानि उक्तानि तेषां परामर्शः क्रियते अट् नाम वयं जानीमः अट् प्रत्याहारः अकारादारभ्य हयवरट् इति सूत्रपर्यन्तं ये वर्णाः सन्ति ते अट् प्रत्याहारान्तर्गताः वर्णाः पुनः कवर्गः कवर्गीयाः वर्णाः पवर्गः पवर्गीयाः वर्णाः आङ् नाम सः उपसर्गः इति उच्यते तत्र नकारस्य इत्संज्ञाया आ इति शिष्यते तत्र कश्चन सन्देहः भवति पदव्यवायेऽपि इति निषेधं बाधितुम् आङ् ग्रहणम् तत्र कश्चन सन्देहः भवति इदानीम् आङ् इति उपसर्गः अस्ति आङ् इत्यत्र ङकारस्य इत्संज्ञा क्रियते किम् अवशिष्यते आकारः आकारः अट् प्रत्याहारे अन्तर्भवति खलु ततश्च अट् इति शब्देनैव आङ् सत्यपि नत्वं सिद्ध्यति पुनः आङ् इति पृथक् उपादानं कुतः आङ् इति उपसर्गः अस्ति तत्र ङकारस्य इत्संज्ञा क्रियते आकारः शिष्यते आकारः अट् प्रत्याहारेषु अन्तर्भवति खलु ततश्च अट् कुफ् आङ् इति मास्तु अट् कुफ् अट् वर्णाः कवर्गीयाः वर्णाः पवर्गीयाः वर्णाः नुम् एतैः व्यस्तैः यथासम्भवं मिलितैश्च रसाभ्यां परस्य नस्य न स्यात् इत्येव वक्तुं शक्यते खलु पुनः आङ् इति पृथक् उपादानं कुतः आकारः अट्स्वेव अन्तर्भवति खलु इति चेत् तत्र समाधानं सः वदति पदव्यवायेऽपि इति निषेधं बाधितुम् आङ् ग्रहणम् तत्र अपरं किञ्चित् सूत्रमस्ति नत्वस्य प्रतिषेधबोधकं किञ्चित् सूत्रं पदौ व्यवायेऽपि इति सूत्रम् इदानीं पदम् इति उच्यते पदेन व्यवाये सत्यपि नकारस्य नत्वं भवति इति तस्य सूत्रस्य अर्थः पदेन व्यवधाने सत्यपि कुतः इदम् अत्र उच्यते तस्य अस्य च कः सम्बन्धः इति चेत् आङ् अत एव उच्यते आङ् नाम कश्चन उपसर्गः सर्वेषामपि उपसर्गाणां पदसंज्ञा वर्तते प्रापरा अपसम् अनुवनिस्निर् दुस्तुर् इति सन्ति खलु उपसर्गा सर्वेषामपि पदत्वं वर्तते
पदत्वं किमर्थम् इति चेत् तेषां स्वातन्त्र्येण प्रयोगार्हता अस्ति इति अभिप्रायः। इदानीं प्रा परा अपसं तत्र प्रा इत्यत्र इदानीं रामः इत्यत्र यथा विसर्गः अस्ति तद्वत् प्रा इत्यत्र प्रः इति नास्ति खलु, कथं तस्य पदत्वम् इति चेत् तस्य लुक् क्रियते। तस्मात् परः यः सुप्रत्ययः तस्य लुक् क्रियते, तत्र प्रत्ययलक्षणमादाय पदसंज्ञा उच्यते। इत्थञ्च सर्वेषामपि उपसर्गाणां कश्चित् अन्म्यूट् मध्ये अस्ति। वाइस कट ಆಗ್ತದೆ ಭಗಿನಿ नेटवर्क वा न श्रूयते न श्रूयते भगिनी अಲ್ಲ ಇದನ್ನ ಒಂದ್ಸತಿ ನೆಟ್ಟು ಆಫ್ कृत्वा ಆನ್ क्रियते चेत् किमपि न वदन्ति अस्मि, चिन्ता मास्तु। वदं वा नेटवर्क कनेक्शन कथम्? श्रूयते वा? हाँ भगिनी श्रूयते अस्तु, तत्र नेट्वर्क् गतमासीत्। अस्तु, तत्र आङ् इति उपसर्गः इति उच्यते स्म। तत्र आङ् इति उपसर्गः, ततश्च सर्वेषामपि उपसर्गाणां किमस्ति, पदसंज्ञा अस्ति। पदसंज्ञा अस्ति इति हेतोः तत्र रसाभ्यां नोणः समानपदे इति सूत्रं, तेन सूत्रेण नत्वं विधीयते। तस्य प्रतिषेधः भवति पदव्यवायेपि। इदानीम् आङ् नाम सः उपसर्गः किञ्च पदसंज्ञकः शब्दः। आङ् आङ्गा नाम आङ् इति उपसर्गेण यदि व्यवधानं भवति चेत् अत्र अनेन सूत्रेण किं कथ्यते, आङ् इति उपसर्गेण व्यवधानम् अस्ति चेदपि नकारादेशः भवति इति उच्यते। यदि अस्मिन् सूत्रे आङ् इत्यस्य उपादानं न क्रियते, केवलम् अट् कवर्ग पवर्ग नुम् एतैः एव व्यवाये किं नकारस्य नकारादेशः भवति इति यदि उच्यते, तर्हि यत्र स्थले रेफशकारः पुनः नकारः तयोर्मध्ये यदि आङ् अस्ति चेत् तदानीं नत्वं न स्यात्। तत्र स्थले पदव्यवायेपि इति नत्वप्रतिषेधः स्यात्। पदेन व्यवाये सति नकारस्य नत्वं न भवति इति तस्य सूत्रस्य अर्थः। इदानीं पदव्यवायेपि इति सूत्रेण तत्र स्थले नकारादेशः न स्यात्। अतः तन्न मा भूत् इत्येतदर्थम् आङ् इति उपसर्गः अत्र योजितः। यद्यपि आङ् इत्यस्य पदत्वमस्ति चेदपि अस्मिन् सूत्रे पृथक् आङ् निर्देशः कृतः इति हेतोः आङ् उपसर्गम् अतिरिच्य अन्ये ये उपसर्गाः सन्ति तैः व्यवधाने नत्वस्य प्रतिषेधः भवति। आङ् उपसर्गेण व्यवधाने सति नत्वं भवति वा इति चेत् अवश्यं भवति, यतोहि आङ् इति पृथक् अत्र सूत्रे उक्तः इति हेतोः। आङ् इति उपसर्गस्य सूत्रे अभिधानात् आङ्गा यदि व्यवधानं भवति चेत् तदानीं नत्वम् अवश्यं भवति। अतः आङ् ग्रहणम् अत्र कृतम्। भवदुक्तः यः संशयः सः युक्त एव। आङ् इत्यत्र अनुबन्धलोपे आकारः अट्सु अन्तर्भवति खलु, ततश्च तेनैव णत्वं सिद्ध्यति खलु इति चेत् सत्यं, परन्तु आङ् ग्रहणस्य पृथक् प्रयोजनं वर्तते। आङ् इत्यस्य उपसर्गत्वात् उपसर्गाणां पदसंज्ञा सद्भावात् कदाचित् पदव्यवायेपि इति नत्वस्य प्रतिषेधः स्यात्, परन्तु नत्वस्य प्रतिषेधः नेष्यते नत्वमिष्यते। अतः तत्र नकारस्य नत्वविधानार्थम् आङ् ग्रहणम् अत्र कृतं वर्तते। इत्थञ्च पदव्यवायेपि इति निषेधं बाधितुम् आङ् ग्रहणम्। नुम् ग्रहणम् अनुस्वारोपलक्षणार्थम्। अत्र नुम् इति उच्यते। नुम् किम् अट् कवर्ग पवर्ग आङ् नुम्। नुम् नाम कयेषः इति चेत् नुम् नाम अनुस्वारः। अनुस्वारः विसर्गः इति उच्यते खलु, जिह्वामूलीयः उपध्मानीयः अनुस्वारः विसर्गः। अत्र नुम् नाम नुमागमः न, अत्र अनुस्वारः इत्यर्थः।
नुं ग्रहणम् अनुस्वारस्य उपलक्षणार्थम् तच्च अकर्तुं शक्यम् अयोगवाहानाम् अट्सु उपदेशस्य उक्तत्वात् परन्तु अत्र दीक्षितैः कश्चन अभिप्रायः कथ्यते इदानीम् अट् कवर्ग पवर्ग आम् नुम् इति पञ्चविधाः निमित्ताः अत्र स्वीकृताः पञ्चविधाः वर्णाः तत्र अट् इति वर्णाः समीचीनाः कवर्गीयाः वर्णाः इत्यपि समीचीनं पवर्गीयाः वर्णाः इत्यपि समीचीनं पुनः आङ् तु अवश्यं कर्तव्यमेव यद्यपि आकारः अट्सु अन्तर्भवति अथापि पदव्यवायेपि इति नत्वस्य प्रतिषेधः प्राप्नोति तन्माभूत् इत्येतदर्थम् आङ्ग्रहणं कर्तव्यमेव परन्तु एषः यः नुम् अस्ति तच्च अकर्तुं शक्यम् परन्तु नुम् इति वक्तव्यमिति नास्ति कुतः नास्ति इति तत्र सन्देहः भवति तत्र कारणमपि सः वदति तच्च अकर्तुं शक्यं तच्च नाम नुम् अकर्तुं शक्यं कुत्र सूत्रे अट्कुप्पाङ् नुम् इति अस्ति खलु तत्र नुम् शब्दः वक्तव्य इत्येव नास्ति तस्य प्रत्याख्यानं कर्तुं शक्यते सूत्रस्य केवलं शब्दस्य नुम् इति शब्दस्य प्रत्याख्यानं कर्तुं शक्यते तर्हि नुम् स्थले कथं नत्वं सिद्ध्यति इति चेत् इदानीमेव उक्तं नुम् नाम अनुस्वारः नाम कैषः इति चेत् तत्र अयोगवाहाः इति कथ्यन्ते अनुस्वारः विसर्गः जिह्वामूलीयः उपध्मानीयः एतेषाम् अयोगवाहाः इति तत्र व्यवहारः शास्त्रेषु दृश्यते एते अयोगवाहाः ये सन्ति ते कुत्र उपदिष्टाः कुत्र सन्ति कुत्रचित् उपदिष्टाः वा इदानीं सम्पूर्णं पाणिनीयं सूत्रं पाणिनीयानि सूत्राणि माहेश्वरसूत्र आधारितानि एव भवन्ति अत एव आदौ माहेश्वरसूत्राणाम् उपदेशः क्रियते तेषां पाठः क्रियते अनन्तरं वृद्धिरादेश इत्यादि सूत्राणां व्याख्यानं क्रियते इत्थञ्च समग्रमपि पाणिनीयं व्याकरणं माहेश्वरसूत्राधारितमेव भवति तेषु माहेश्वरसूत्रेषु एतेषाम् अयोगवाहानां कुत्र अस्ति व्यवहारः कुत्रचिदस्ति वा ऐ उन् रोल् रुट् एवोङ् ऐऔज् कुत्रापि सूत्रे नास्ति तर्हि अयोगवाहाः इति भवन्तः कथं वदन्ति पुनः श्रूयते श्रूयते वा हाँ भगिनी बट तद्वा